ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಎಲ್ಲೂ ಸಿಗದ ಅಪರೂಪದ ಪಂಚಕನ್ಯೆಯರ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಪಂಚಕನ್ಯೆಯರ ಹೆಸರನ್ನು ಈ ವಿಡಿಯೋದಲ್ಲಿ ಮುಂದೆ ಹೇಳಿದ್ದೇನೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳಿದ್ರೆ ಎಂಬತ್ನಾಕು ಲಕ್ಷ ಜನ್ಮಗಳ ಮಹಾಪಾಪಗಳು ಕೂಡ ನಾಶವಾಗುತ್ತವೆ ಮಹಾಪಾತಕಗಳು ಬರುವ ಮೊದಲೇ ನಾಶವಾಗುತ್ತವೆ ಸುಖದ ಕೊರತೆ ಬರುವುದಿಲ್ಲ ದೀರ್ಘ ಸುಮಂಗಲತ್ವದ ಭಾಗ್ಯ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಸಂಸಾರದ ಎಲ್ಲಾ ಭಯ ದೂರವಾಗುತ್ತದೆ ಪಂಚಕನ್ಯೆಯರ ಹೆಸರು ಅಹಲ್ಯ ದ್ರೌಪದಿ ಕುಂತಿ ಕೆಲವರು ಕುಂತಿ ಮಾತೆಯ ಜಾಗದಲ್ಲಿ ಸೀತೆ ಮಾತೆಯ ಹೆಸರನ್ನು ತೆಗೆದುಕೊಳ್ಳುತ್ತಾರೆ ಇನ್ನೂ ಎರಡು ಪಂಚಕನ್ಯೆಯರು ತಾರಾ ಹಾಗೂ ಮಂಡೋದರಿ ಈ ಐದು ತಾಯಂದಿರು ಮದುವೆಯಾಗಿದ್ದರೂ ಕೂಡ ಅವರನ್ನು ಕನ್ಯೆಯರು ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ ಏಕೆಂದರೆ ಅವರು ಅಷ್ಟೊಂದು ಪವಿತ್ರರಾಗಿದ್ದಾರೆ ಮತ್ತು ಅವರಲ್ಲಿ ಕನ್ಯೆಯರಲ್ಲಿ ಇರುವಷ್ಟೆಯೇ ತಪಶಕ್ತಿ ಇದೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಹನುಮಂತ ದೇವರು ಈಗ ಭೂಮಿಯಲ್ಲಿ ಎಲ್ಲಿದ್ದಾರೆ ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ಪರ್ವತದಲ್ಲಿ ಸರಿಯುತ್ತರ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಉಮಾಶಂಕರಿ ಉಮಾಶಂಕರಿಯವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವಾ ಅಹಲ್ಯಾ ತಾಯಿ ಯಾರ ಪತ್ನಿ ಎ ಅತ್ರಿ ಮಹರ್ಷಿಗಳ ಪತ್ನಿ ಬಿ ಗೌತಮ ಮಹರ್ಷಿಗಳ ಪತ್ನಿ ಸಿ ಭೃಗು ಮಹರ್ಷಿಗಳ ಪತ್ನಿ ಡಿ ಕಶ್ಯಪ ಮಹರ್ಷಿಗಳ ಪತ್ನಿ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವೀಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಪಂಚಕನ್ಯೆ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಪಂಚಕನ್ಯೆಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸವ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಆನ್ಲೈನ್ ಇಂದ ಅಗರಬತ್ತಿಯನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅಗರಬತ್ತಿಯನ್ನು ಖರೀದಿಸಬಹುದು ಕೃಷ್ಣ ವಾಸುದೇವಾಯ ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್ ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ ಅಹಲ್ಯ ದ್ರೌಪದಿ ಕುಂತಿ ತಾರಾ ಮಂಡೋದರಿ ತಥಾ ಪಂಚಕನ್ಯಾ ಸ್ಮರೆ ನಿತ್ಯಂ ಮಹಾಪಾತಕನಾಶನ ಅಹಲ್ಯ ದ್ರೌಪದಿ ಕುಂತಿ ತಾರಾ ಮಂಡೋದರಿ ತಥಾ पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्या द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्या द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्या द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्या द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्या द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्या द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्या द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्या द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् कुन्ती तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्या कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम्

अहल्या अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम्

अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः महापातकनाशनम् कुन्ती तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्या अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् कुन्ती तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदीकुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे कुन्ती तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी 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 कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदीकुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् कुन्ती तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्या अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्या अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् कुन्ती तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं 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 महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदीकुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे नित्यं महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा कन्याः स्मरेहल्याद्रौपदी कुन्ती तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्याद्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम् अहल्या द्रौपदी कुन्ती तारामण्डोदरी तथा पञ्चकन्याः स्मरे महापातकनाशनम्